श्रीगणेशाय नमः श्रीसरस्वत्यै नमः श्रीगुरुभ्योय नमः श्रीकुलदेवताय नमः अविघ्नमस्तु ॐ नारायणाय नमः ॐ नराय नरायनरुत्तमाय नमः ॐ सरस्वतीदेवे नमः ॐ वेदव्यासाय नमः अस्य श्रीदेवी कवचस्य ब्रह्मा ऋषि अनुष्टूपछन्दं चामुण्डादेवताम् अङ्गन्यासोक्तुमातरो बीजं दिग्बन्देवतास्तत्त्वं श्रीजगदम्बाप्रीत्यर्थे सप्तशती पाठाङ्गजपे विनियोगः ॐ नमचण्डिकायै मार्कण्डेय उवाच ॐ यद् परमं लोके सर्वरक्षाकरं नृणां यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामहं ब्रह्मोवाच अस्ति गुह्यतमं विप्रं सर्वभूतोपकारकं दिव्यास्तु कवचं पुण्यं तच्छृणुष्वं महामुने प्रथमं शैलपुत्रीति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कुष्माण्डेति चतुर्थकम् पञ्चं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तं कालरात्रिश्च महागौरीति चाष्टमं नवं च नवदुर्गा प्रकीर्तिताम् उक्तानेतानि नामानि ब्रह्मणैव महात्मनाम् अग्नीनां दह्यमानस्तु शत्रुमध्ये गतो रणे विषमे दुर्गमे शैव गतः न तेषा जायते किञ्चिदशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहीं यैस्तु भक्त्या स्मृता नूनं तेषा सिद्धिः प्रजायते ए त्वां स्मरन्ति देवेशी रक्षसे तान्न संशयः प्रेतसंस्था तु चामुण्डा वाराही महिषासनाम् इन्द्रीगदसमारूढां वैष्णवी गरुडासना माहेश्वरी वृषारूढा लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रियां श्वेतरूपधरा देवी ईश्वरी वृषवाहनां ब्राह्मी हंससमारूढा सर्वाभरणभूषिताम् इत्येतामातरं सर्वां सर्वयोगसमन्विता नानाभरणशोभाढ्या नानारत्नोपशोभिता दृश्यन्ते रथमारूढा देव्यक्रोधसमाकुलां शङ्खचक्रगदां शक्ति हलं च मुसलायुधम् खेटकं तोमरश्चैवं परशुपाशमेव च कुन्तायुधं त्रिशूलं च शारङ्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानां भयाय च धारयन्त्यायुधा नित्यं देवानां च हिताय नमस्ते स्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिने त्राहिमां देवि दुष्प्रेक्षे शत्रूणां भयवर्धिनीं प्राचां रक्षतु मामैन्द्रि अग्नेयामग्निदेवतां अगने दक्षिणेऽवतु वाराहि नैरुत्या खड्गधारिणी प्रतीचां वारुणी रक्षद् वायव्या मृगवायिनी उदीचाम रक्षकौबेरी ईशान्या शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षद् ददस्तात् वैष्णवी तथा एवं दश दिशा रक्षचामुण्डा शववाहनाम् जयामे अग्रतास्थातु विजयास्थातु पृष्ठतः अजिता वामपार्श्वे तु दक्षिणे चापराजितां शिखा मे द्योतिनि रक्षे धूमामुर्निर्ववस्थितां मालाधरी ललाटेश्च भ्रुवो रक्षे यशस्विनीं त्रिनेत्राश्च भ्रुवर्मध्ये यमघण्टाश्च नासिके शङ्खिने चक्षुशोर्मध्ये श्रोत्ररियो द्वारवासिनी कालिका रक्षित, कर्णमूले नासिकाया नासिकायाच्च सुगन्धाच्च उत्तरोष्ठे च चर्चिकाम् अधरे चामृतकलां जिह्वाया च सरस्वती दत्तान् रक्षतु कौमारी कण्ठमध्ये तु चण्डिका घण्टिकाचित्रघण्टाश्च महामायाश्च तालुके कामाक्षी चिबुकं रक्षे मे सर्वमङ्गला ग्रीवाया भद्रकारीश्च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिर्कण्ठे नलिका नलकुवरीं खट्गधारिण्यभौ स्कन्धौ बाहुमे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेन् दम्बिका चाङ्गुलीस्तूलेश्वरी रक्षेन् कुक्षोन् रक्षेन् नलेश्वरी स्तनौ रक्षे महालक्ष्मीर्मनश्शोकविनाशिनी हृदयं ललितादेवी उदरं शूलधारिणी नाभौच्च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा कटियं भगवती रक्षेद जानुनि विन्ध्यवासिनी भूतनाथाश्च मेढ्रं मे उरु महिषवाहिनी जङ्गे महाबला प्रोक्ता सर्वकामप्रदायिनी गुल्फयोर्नारसंहित्य पादौ चामीत तेजसि पादाङ्गुली श्रीर्मे रक्षित्पादान्धस्थलवासिनी नखा द्रष्टा करालिश्च केशैश्चरोर्ध्वकेशिनी रोमकूपेषु कौबेरी त्वचं वागेश्वरी तथा रक्तमज्जावसामन्सान्स्ति मेन्दासि पार्वती अन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखी नखेज्ज्वालाम् अभेद्या सर्वसन्दिषु शुक्रं ब्रह्माणि मे रक्षे छायाछत्रेश्वरी तथा अहङ्कारं मनोर्बुद्धि रक्ष मे धर्मचारिणि प्राणापानौ तथा व्यानं समानो दानमेवज्य वज्रहस्ताच्च मे रक्षेत् प्राणकल्याणशोभनां रसरूपे च गन्धे च शब्दस्पर्शे च योगिने सत्वरजस्तमश्चैवं रक्षेन्नारायणे सदा आयुरक्षतु वाराही धर्म रक्षतु वैष्णवीं यशकीर्तिश्च लक्ष्मीश्च सदा रक्षतु वैष्णवी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके पुत्रान् रक्षे महालक्ष्मीर भार्या रक्षतु भैरवी मार्गक्षेमकरी विजया सर्वता स्थिता रक्षाहीनं तु यैस्थानं वर्जितं कवचेन तु तत्सर्वरक्ष मे देवी जयन्ती पापनाशिने पदमेकं न गच्छेतु यदिच्छेश्यो महात्मना कवचेनावृतो नित्यं यत्र यत्राधिगच्छति तत्र तत्रार्थलाभस्य विजयसार्वकामिकां यन् काम यन् कामयन्ति कामं तं तं प्राप्नोति निश्चितं परमेश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यम् सङ्ग्रामेश्व पराजिता त्रैलोक्ये तु भवेत् पूज्यं कवचेनावृतं पुमान् इदं तु देव्या कवचं देवानामपि दुर्लभं यन् पठेन् प्रयन्तो नित्यं त्रिसन्ध्यश्रद्धयान्वितं दैवीकला भवेत्तस्य त्रैलोक्येष्वपराजिता जीवेद्वर्षशतं साङ्ग्रामपमृत्युविवर्जितः नश्यन्ति व्याधय सर्वे लुता विस्फोटकादय स्थावरं जङ्गमं वापि कृत्रिं चापि यद्विषम् आभिचारिणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराखेचराश्चैव जलदास्योपदेशिकां सहजाकुलजामाला शाकिने डाकिने तथा अन्तरिक्षचराघोरा डाकिन्यस्य महाबलां गृहभूतपिशाच्च यक्षगन्धर्वराक्षसां ब्रह्मराक्षसवेताला पुष्माण्डाभैरवादय नश्यन्ति दर्शनातस्य कवचे हृदि संस्थिते मनोन्नतिर्भवेद्राज्ञस्ते जो वृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशती चण्डी कृत्वा तु कवचं पुरा यावद् भूमण्डलधत्ते सशैलवनकाननं तावत् तिष्ठन्ति मेन्दिन्या सन्तति पुत्रपौत्रिकी देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया लभते परं रूपं शिवेन सह मोदते इति श्रीवाराहपुराणे हरिहरब्रह्मविरचितं कवचं समाप्तं श्रीजगदम्बारपर्णमस्तु